ओ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् उपलभमानः हि यस्मात् सर्वत्र सर्वभूतेषु समवस्थितं तुल्यतया अवस्थितम् ईश्वरम् अतीतानन्तरश्लोकोक्तलक्षणम् इत्यर्थः। समं पश्यन् किम् न हिनस्ति हिंसां न करोति आत्मना स्वेन एव स्वम् आत्मानं ततः तत् अहिंसनात् याति परां प्रकृष्टां गतिं मोक्षाख्याम्। ननु नैव कश्चित् प्राणी स्वयं स्वम् आत्मानं हिनस्ति। कथम उच्यते अप्राप्तं न हिनस्ति इति? यथा न पृथिव्याग्निश्चेतव्यः नान्तरिक्षे इत्यादि। न एषः दोषः अज्ञानाम् आत्मतिरस्करणोपपत्तेः। सर्वो हि अज्ञः अत्यन्तप्रसिद्धं साक्षात् अपरोक्षात् आत्मानं तिरस्कृत्य अनात्मानम् आत्मत्वेन परिगृह्य तम् अपि धर्माधर्मौ कृत्वा उपात्तम् आत्मानं हत्वा अन्यम् आत्मानम् उपादत्ते। न नैवं तं चैवं हत्वा अन्यम् एव तमपि हत्वा अन्यम् इति एवम् उपात्तम् उपात्तम् आत्मानं हन्ति इति आत्मः सर्वः अज्ञः। यस्तु परमार्थात्मा असौ अपि सर्वदा अविद्यया हतः इव विद्यमानफलाभावात् इति सर्वे आत्महनः एव अविद्वांसः। यस्तु इतरः यथोक्तात्मदर्शी सः उभयथापि आत्मना आत्मानं न हिनस्ति न हन्ति ततः याति परां गतिं यथोक्तं फलं तस्य भवति इत्यर्थः। सर्वभूतस्थं ईश्वरं समं पश्यन् न हिनस्ति आत्मना आत्मानम् इति उक्तम्। तत् अनुपपन्नम् स्वगुणकर्मवैलक्षण्यभेदभिन्नेषु आत्मसु इति एतत् आशङ्क्य आह। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। प्रकृत्या प्रकृतिः भगवतः माया त्रिगुणात्मिका मायां तु प्रकृतिं विद्यात् इति मंत्रवर्णनात् तया प्रकृत्या एव च न अन्येन महदादिकार्यकारणकारपरिणतया कर्माणि वाङ्मनःकायारभ्याणि क्रियमाणानि निवर्त्यमानानि सर्वशः सर्वप्रकारैः यः पश्यति
उपलभते। तथा आत्मानं क्षेत्रज्ञम् अकर्तारं सर्वोपाधिविवर्जितं सः पश्यति, सः परमार्थदर्शी इति अभिप्रायः। निर्गुणस्य अकर्तुः निर्विशेषस्य आकाशस्य एव भेदे प्रमाणानुपपत्तिः इत्यर्थः। पुनः अपि तदेव सम्यक् दर्शनं शब्दान्तरेण प्रपञ्चयति। यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। यदा यस्मिन् काले भूतपृथग्भावं भूतानां पृथग्भावं पृथक्त्वम् एकस्मिन् आत्मनि स्थितम् एकस्थम् अनुपश्यति। शास्त्राचार्योपदेशम् अणु आत्मानं प्रत्यक्षत्वेन पश्यति, आत्मा एव इदं सर्वम् इति। ततः एव च तस्मात् एव च विस्तारम् उत्पत्तिं विकासम् आत्मतः प्राणः, आत्मतः आशा, आत्मतः स्मरः, आत्मतः आकाशः, आत्मतः तेजः, आत्मतः आपः, आत्मतः आविर्भावतिरोभाव भावौ आत्म आविर्भावतिरोभावात्मतः अन्नम् इति एवमादिप्रकारैः विस्तारं यदा पश्यति ब्रह्म सम्पद्यते, ब्रह्मैव भवति तदा तस्मिन् काले इत्यर्थः। एकस्य आत्मनः सर्वदेहात्मत्वे तद्दोषसम्बन्धे प्राप्ते इदम् उच्यते। अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वात् अनादेः भावः अनादित्वम्, आदिः कारणं तत् यस्य नास्ति तत् अनादि। यत् हि आदिमत् तत् स्वेन आत्मना व्येति। अयं तु अनादित्वात् निरवयवः इति कृत्वा न व्येति। तथा निर्गुणत्वात् सगुणः हि गुणव्ययात् वेति। अयं तु निर्गुणत्वाच्च न व्येति इति। परमात्मा अयम् अव्ययः, न अस्य व्ययः विद्यते इति अव्ययः। यतः एवम् अतः शरीरस्थः अपि शरीरेषु आत्मनः उपलब्धिः भवति इति शरीरस्थः उच्यते। तथापि न करोति, तद् अकरणात् एव तत्फलेन न लिप्यते। यः हि कर्ता सः कर्मफलेन लिप्यते। अयं तु अकर्ता, अतः न फलेन लिप्यते इत्यर्थः। कः पुनः देहेषु करोति लिप्यते च। यदि तावत् अन्यः परमात्मनः देही करोति लिप्यते च ततः इदम् अनुपपन्नम् उक्तं क्षेत्रज्ञेश्वरैकत्वं क्षेत्रज्ञं चापि मां विद्धि इत्यादि। अथ नास्ति ईश्वरात् अन्यः देही, कः करोति लिप्यते च इति वाच्यम्। परः वा नास्ति इति सर्वथा दुर्विज्ञेयं दुर्वाच्यं च इति। भगवत्प्रोक्तम् औपनिषदं दर्शनं परित्यक्तं वैशेषिकैः सांख्यार्हतबौद्धैश्च
तत्र अयं परिहारः भगवता स्वेनैव उक्तः स्वभावस्तु प्रवर्तते इति। अविद्यामात्रस्वभावः हि करोति लिप्यते इति व्यवहारः भवति, न तु परमार्थतः एकस्मिन् परमात्मनि तत् अस्ति। अतः एतस्मिन् परमार्थसाङ्ख्यदर्शने स्थितानां ज्ञाननिष्ठानां परमहंसपरिव्राजकानां तिरस्कृता विद्याव्यवहाराणां कर्माधिकारः नास्ति इति तत्र तत्र दर्शितं भगवता। किम् इव न करोति न लिप्यते इति अत्र दृष्टान्तम् आह। यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा सर्वगतं व्यापी अपि यत् सौक्ष्म्यात् सूक्ष्मभावात् आकाशं खं न उपलिप्यते न संबध्यते सर्वत्र अवस्थितः देहे तथा आत्मा न उपलिप्यते। किंच यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारतम्। यथा प्रकाशयति अवभासयति एकः कृत्स्नं लोकम् इमं रविः सविता आदित्यः तथा तद्वत् महाभूतादि धृत्यन्तं क्षेत्रम् एकः सन् प्रकाशयति। कः क्षेत्री परमात्मा इत्यर्थः। रवि दृष्टान्तः अत्र आत्मनः उभयार्थः अपि भवति। रविवत् सर्वक्षेत्रेषु एकः एव आत्मा अलेपकः च इति। समस्ताध्यायार्थोपसंहारार्थः अयं श्लोकः। क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। क्षेत्रक्षेत्रज्ञयोः यथा व्याख्यातयोः एवं यथा प्रदर्शितप्रकारेण अनन्तरम् इतरेतरवैलक्षण्यविशेषं ज्ञानचक्षुषा शास्त्राचार्यप्रसादोपदेशजनितम् आत्मप्रत्ययिकं ज्ञानं चक्षुः तेन ज्ञानचक्षुषा भूतप्रकृतिमोक्षञ्च भूतानां प्रकृतिः अविद्यालक्षणा अव्यक्ताख्या तस्याः भूतप्रकृतेः मोक्षणम् अभावगमनं च ये विदुः विजानन्ति यान्ति गच्छन्ति ते परं परमात्मतत्त्वं ब्रह्म न पुनः देहम् आददते इत्यर्थः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः इति श्रीमद् परमहंस परिव्राजक आचार्य पूज्यपाद श्री शंकर भगवता कृतौ श्रीमद्भगवद्गीता भाष्ये क्षेत्र क्षेत्रज्ञयोगः नाम त्रयोदशोऽध्यायः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते।
ॐ शान्ति शान्ति शान्तिः।